श्री हनुमत पंचरत्नम। वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं
शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं
दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं
सीतापतिदूताद्यं वातात्मजमद्यभावयेरुद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्यभावयेरुद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्यभावयेरुद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं
बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति वीताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छम् सीतापतिदूताद्यं वातात्मजमद्य भावयेरुद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदला विपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्थिः प्रकटीकृतरामवैभवस्फूर्ति दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्ति वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृक्षं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनस्तुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति इति श्रीमच्छङ्करभगवतः कृतो हनुमत्पञ्चरत्नं सम्पूर्णम्।